रुचिरा प्रथमो भागः षष्ठ वर्गाय संस्कृत पाठ्यपुस्तकम् प्रवाचकः पाठकोपनाम राजीव नायनः प्रथमः पाठः शब्द परिचयः एषः कः एषः चषकः किम् एषः बृहत् नो एषः लघु सः कः सः सौचिकः सौचिकः किं करोति किं सः खेलति नो सः वस्त्रं सिप्यति एतौ कौ एतौ शुनकौ अस्तः किं एतौ गर्जतः नो एतौ उच्चैः बुक्कतः तौ कौ तौ बलिवर्दौ अस्तः किं तौ धावतः नो तौ क्षेत्रं कर्षतः एते के एते स्यूताः सन्ति किम् एते हरितवर्णाः नहि एते नीलवर्णाः सन्ति ते के ते वृद्धाः सन्ति किम् ते गायन्ति नहि ते हसन्ति चषकः गिलास बृहत् बड़ा सौचिकः दर्जी खेलति खेलता है सिप्यति सिलाई करता है शुनकौ दो कुत्ते गर्जतः गरजते हैं उच्चैः जोर से एतौ ये दोनों बुक्कतः भौंकते हैं बलिवर्दौ दो बैल धावतः दौड़ते हैं कर्षतः जोतते हैं या जोत रहे हैं वृद्धाः बूढ़े गायन्ति गाते हैं या गायन करते हैं हसन्ति हंसते हैं स्यूताः थैले हरितवर्णाः हरे रंग के नीलवर्णाः नीले रंग के अभ्यासः उच्चारणं कुरुतो छात्रः गजः घटः शिक्षकः मकरः दीपकः मयूरः बिडालः अश्वः शुकः मूषकः चन्द्रः बालकः चालकः गायकः चित्राणि दृष्ट्वा पदानि उच्चारयत कृषकः वृषभः भल्लूकः मण्डूकः कपोतः पर्यङ्कः दूरभाषः काकः सौचिकः